श्रीमद् वाल्मीकि रामायणं बालकाण्डम् अष्टादशः सर्गः। क्रत्वनुष्ठानात् द्वादशे मासि श्रीरामावतारो लक्ष्मणादीनां चोत्पत्तिः। दिव्ययोध्यायां चोत्सवः। सर्वेषां संस्करणं विश्वामित्रागमनञ्च। निर्वृत्ते तु क्रतौ तस्मिन् हयमेधे महात्मनः, प्रतिगृह्यमरा भागान् प्रतिजग्मुर्यथा गतम्। समाप्तदीक्षणा दीक्षानियमः, पत्नीगणसमन्वितः, प्रविवेशपुरीं राजा सभृत्यबलवाहनः। यथार्हं पूजितास्तेन राज्ञा च पृथिवीश्वराः, मुदिता प्रययुर्देशान् प्रणम्य मुनिपुङ्गवम्। श्रीमतां गच्छतां तेषां स्वगृहाणि पुरा ततः। बलानि राज्ञां शुभ्राणि प्रहृष्टानि च काशिरे। गतेषु पृथिवीशेषु राजा दशरथः पुनः प्रविवेशपुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान्। शान्तया प्रययौ सार्धं मृष्यशृङ्गः सुपूजितः, अनुगम्यमानो राज्ञा च सानुयात्रेण धीमता। एवं विसृज्यतान् सर्वान् राजा सम्पूर्णमानसः। उवास सुखितस्तत्र पुत्रोत्पत्तिं विचिन्तयन्। ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः। ततश्च द्वादशे मासे चैत्रे नवमिकेतितौ नक्षत्रे दितितैवत्ये सर्वोच्च संस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पतान्विन्दुना सह। प्रोद्यमाने जगन्नाथं सर्वलोक नमस्कृतं, कौसल्या जनयद् रामं दिव्यलक्षण संयुतं। विष्णोर्नर्धं महाभागं विष्णोरर्धं महाबाहं पुत्रमैक्ष्वाकुनन्दनं। लोहिताक्षं महाबाहुं रक्तोष्टं दुन्दुभिस्वनम्। कौसल्या शुशुभे तेन पुत्रेणामित तेजसा, यथा वरेण देवानामदितिर्वज्रपाणिना। भरतो नाम कैकेय्यां यज्ञे सत्यपराक्रमः, साक्षाद् विष्णोश्चतुर्भागः सर्वैः समुदितो गुणैः। अत लक्ष्मणशत्रुघ्नो सुमित्रा जन यत्सुतौ, वीरौ सर्वास्त्रकुशलौ विष्णोरर्धसमन्वितौ। पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्निधिः, सार्पे जातौ तु सौमित्र कुलीरेभ्युदितेरवौ। राज्ञः पुत्रा महात्मानश्चत्वारो जज्ञिरे पृथक्। गुणवन्तोऽनुरूपाश रूप्यो प्रोष्टपदोपमाः। जहुःकलञ्च गन्धर्वानृतृष् चाप्सरोगणाः। देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च सर्वात्पतत्। उत्सवश्च महानासीत् अयोध्यायां जनाकुलः। रत्याश्च जनसंवादा नटनर्तकसङ्कुलाः। गायनैश्च विरावीण्यो वादनैश्च तथा परैः। विरेजुर्विपुलास्तत्र सर्वरत्नसमन्विताः। प्रदेयांश ददौ राजा सूतमागध बन्दिनां। ब्राह्मणेभ्यो ददौ
तं गोधनानि सहस्रशः अतीत्यैकादशाहन्तु नाम कर्म तथाकरोत् ज्येष्ठं रामं महात्मानं भरतं कैकयीसुतं सौमित्रीं लक्ष्मणामिति शत्रुघ्नमपरं तथा वसिष्ठः परमप्रीतो नामानि कुरुते तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अददद्ब्राह्मणानां च रत्नौधमलं बहु तेषां जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषां केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो भूतानां स्वयं भूरिव सम्मतः सर्वे वेदवितशूरा सर्वे लोकहिते रताः सर्वे ज्ञानोपसम्पन्ना सर्वे समुदिता गुणैः तेषामपि महातेजा रामः सत्यय पराक्रमः इष्ट सर्वस्य लोकस्य शशाङ्क इव निर्मलः गजस्कन्धेष्वश्वपृष्ठे च रथचर्यासु सम्मतः धनुर्वेदे च निरतः पितुः शुश्रूषणे रतः बाल्यात् प्रभृति सुस्निग्धो लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नो बहिः प्राणैवापरः न च तेन विना निद्रां लभते पुरुषोत्तमः मृष्टमन्नम् उपानीतम् अश्नाति न हि तं विना यदा हि हयमारूढो मृगायां याति राघवः अतैनं पृष्ठतोभ्येति स धनुः परिपालयन् भरतस्यापि शत्रुघ्नो लक्ष्मणावरजो हि समः लक्ष्मणावरजो हि सः प्राणैः प्रियतरो नित्यं तस्य चासीत् तथा प्रियः स चतुर्भिर्महाभागैः पुत्रै दशरथः प्रियैः भजूव परमप्रीतो देवैग्वि पितामहः ते यदा ज्ञानसम्पन्ना सर्वे समुदिता गुणैः हीमन्तकीर्तिमन्तश्च सर्वज्ञदीर्घदर्शिनः तेषामेवं प्रभावाणां सर्वेषां दीप्ततेजसां पिता दशरथो हृष्ट ब्रह्मालोकाधिपो यथा ते चापि मनुजव्याघ्रा वैदिकाध्ययने रथाः पितृशुश्रूषम नरता धनुर्वेदे च निष्ठिताः अत राजा दशरथस्तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्यायः स बान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन् महातेजा विश्वामित्रो महामुनिः सराज्ञो दर्शनाकाङ्क्षी द्वाराध्यक्षानुवाचः शीघ्रमाख्यात मां प्राप्तं कौशिकं गाधिनः सुतं तच्छ्रुत्वा वचनं तस्य राज्ञो वेश्म प्रदुर्ध्रुवुः तच्छ्रुत्वा वचनं तस्य राज्ञो वेश्म प्रदुद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनं विश्वामित्रमृषिं तदा प्राप्तमावेदयामासुर्नृपायेक्ष्वाकय इक्ष्वाकवे तदा तेषां तद्वचनं श्रुत्वा स पुरोदासमाहितः प्रत्युज्जगाम संहृष्टो ब्रह्माणामिव
वासवः सदृष्ट्वा ज्वलितं दीप्त्या तापसं संशितव्रतम् प्रहृष्टवदनो राजा ततोऽध्यमुपाहारयत् स राज्ञः प्रतिगृह्याढ्यं शास्त्रदृष्टेण कर्मणा कुशलं वाचाव्ययं चैव पर्यपृच्छन्नराधिपम् पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिको राज्ञः पर्यपृच्छत्सु धार्मिकः अपि ते सन्नता सर्वे सामन्तरिपवोजिताः दैवं च मानुषं चैव कर्म ते माध्वनुष्ठितं साध्वनुष्ठितं दैवं च मानुषं चैव कर्म ते साध्वनुष्ठितं वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषीश तान्यथा न्यायं महाभाग उवाचः ते सर्वे हृष्टमनसस्तस्य राज्ञो निवेश दिविषुः पूजितास्तेन निषेदुश्च यथार्हतः अतः हृष्टमना राजा विश्वामित्रं महामुनिम् उवाच परमोदारो हृष्टस्तमभिभूज पूजयन् यथा मृतस्य सम्प्राप्तिर्यथा वर्षमनूदके यथा सदृशदारेषु पुत्रजन्म प्रजस्य वै प्रणष्टस्य यथा लाभो यथा हर्षो महोदयः तथैव गमनं मन्ये स्वागतं ते महामुने कञ्चते परमं कामं करोमि कुमु हर्षितः पात्रभूतोऽसि मे ब्राह्मन् दिष्टया दिष्ट्या प्राप्तोऽसि न मानद अद्य मे सफलं जन्म जीवितं तु सुजीवितं यस्माद्विप्रेन्द्र मद्राक्षं सप्रभाता निशा मम पूर्वं राजर्षि शब्देन तपसा द्योतित प्रभः ब्रह्मर्षि त्वं मनुप्राप्तः पूज्योऽसि बहुधा मया तदभ्युतम भू विप्र पवित्रं परमं मम शुभक्षेत्रगतश्चाहं तव सन्दर्शनात् प्रभो ब्रूहि यत् प्रार्थितं तुभ्यं कार्यमागमनं प्रति इच्छाम्यनु गृहीतो हे त्वदर्थं परिवृद्धये कार्यस्य विमर्शं च गन्तुमर्हसि सुव्रत कर्ता चाहमशेषेण दैवतं हि भवान् मम मम चायमनुप्राप्तो महानभ्युदयो द्विज तवा गमनज कृत्स्नो धर्मश्चानुत्तमो द्विज इति हृदय सुखं निशम्य वाक्यं श्रुतिसुखमाप्यमाप्मवता विनीतमुक्तं प्रतितगुणयशागनैर्विशिष्ट परमऋषिः परमं जगामहर्षम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डेऽष्टादशसर्गः।